एपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहं प्रभाकरप्रसादः श्री लालबहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायक अध्यापकः माननीयोदयः। अद्य पाठः द्रव्यपदार्थविवेचनम् इति विषये प्रवर्तते। माननीयोदयग्रन्थः मीमांसादर्शनेन सम्बद्धः। मीमांसादर्शनञ्च धर्मविचारार्थं प्रवृत्तम्। अतः अत्र प्रश्नः भवति, धर्मविचारार्थं प्रवृत्ते मीमांसाशास्त्रे पदार्थविवेचनस्य का आवश्यकता इति। तत्रोच्यते, यद्यपि मीमांसाशास्त्रं धर्मविचारार्थं प्रवृत्तं वेदवाक्यार्थविचारद्वारा वेदवाक्यैः प्रतिपादितः धर्मः कः इति निरूपणमेव अस्य मुख्यम् उद्देश्यं। तथापि अत्र धर्मे वेद एव प्रमाणं, वेदातिरिक्तं प्रत्यक्षादिकं न प्रमाणम् इत्यादौ वक्तव्यं भवति। तदर्थं किं नाम प्रमाणम् इति प्रमाणनिरूपणार्थं प्रमाणमिदं कस्य प्रमेयस्य ज्ञापकम् इति प्रमेयपदार्थानामपि विचारः अपेक्षितः। अतः अत्र आदौ प्रमाणानां विवेचनं कृतं। यतः मानाधीनां मेयसिद्धिः इति मानस्य प्रधानत्वात् आदौ मानस्य निरूपणं कृतं। तदनन्तरं प्रमेयपदार्थानां विवेचनं प्रवर्तते। तत्र प्रमेयविषये दार्शनिकानां बहुधा मतभेदाः सन्ति। तत्र अद्वैतवेदान्तिनः पदार्थद्वयमेव अस्ति, दृक् दृश्यञ्चेति स्वीकुर्वन्ति। तार्किकाः अर्थात् तत्र न्यायदर्शने षोडशपदार्थाः स्वीक्रियन्ते। वैशेषिकदर्शने च षड् भावपदार्थाः स्वीक्रियन्ते। अस्मिन् मीमांसादर्शने पञ्चपदार्थाः स्वीक्रियन्ते। अस्मिन् मीमांसादर्शने इति चेत् अयं माननीयोदयग्रन्थः भाट्टप्रस्थानेन सम्बद्धः। अत्र भाट्टप्रस्थाने पञ्चपदार्थाः स्वीक्रियन्ते। प्रभाकरप्रस्थाने च अष्टौ पदार्थाः स्वीक्रियन्ते। अत्र पञ्चपदार्थानां मध्ये प्रथमः पदार्थः द्रव्यपदार्थः। पदार्थानां विवेचनस्य का आवश्यकता चेत् ऋषयोऽपि पदार्थानां नान्तं यान्ति पृथक्त्वशः लक्षणेन च सिद्धानाम् अन्तं यान्ति विपश्चितः इति। इह संसारे पदार्थाः बहवः सन्ति। तत्र एकैकस्य पदार्थस्य विवेचनम् अशक्यमेव। अतः लक्षणेन पदार्थानां विभागः क्रियते। तत्र विभागार्थं लक्षणम् अपेक्षते। द्रव्यम् इति प्रथमपदार्थः। तत्र किं तस्य लक्षणं, कथम् अयं पदार्थः पदार्थान्तरेभ्यः भिन्नः इति विवेचनार्थम् आदौ लक्षणम् अपेक्षितं। तत्र मीमांसादर्शने परिमाणगुणाधारो द्रव्यम् इति द्रव्यलक्षणं स्वीक्रियते। न्यायदर्शनेपि द्रव्यपदार्थः स्वीकृतः। वैशेषिकदर्शने द्रव्यस्य लक्षणं स्वीकृतमस्ति, गुणाधारो द्रव्यम्। अत्र च गुणाधारो द्रव्यमिति द्रव्यलक्षणं त्यक्तं, परिमाणगुणाधारो द्रव्यमिति लक्षणं स्वीक्रियते। एतत् किमर्थमिति चेत् गुणाधारो द्रव्यम् इत्यस्मिन् लक्षणे अतिव्याप्तिदोषो अस्ति। अतिव्याप्तिदोषो नाम कः इति चेत् लक्षणं लक्ष्यात् भिन्ने यदि गच्छति चेत् तदा अतिव्याप्तिर्भवति। यथा गोः शृङ्गित्वं लक्षणं कथ्यते चेत् अस्य लक्षणस्य महिषादौ अतिव्याप्तिः। एवं गुणाधारो द्रव्यम् एतल्लक्षणं गुणादावेव अतिव्याप्तं। यथा
तत् संख्यापि गुणः इति न्यायदर्शनेपि स्वीक्रियते, भाट्टप्रस्थानेपि स्वीक्रियते। अयं संख्याख्यः गुणः गुणेष्वपि अस्ति, 24 गुणाः। एवं सामान्येपि अस्ति 10 जातयः। अतः गुणादिषु संख्याख्यगुणस्य सत्वात् गुणाधारो द्रव्यम् इति लक्षणस्वीकारे अतिव्याप्तिदोषः भवति। अतः इदं लक्षणं त्यक्तं परिमाणगुणाधारो द्रव्यमिति लक्षणं स्वीक्रियते। परिमाणगुणाधारो द्रव्यमिति लक्षणम् एतद् सर्वेषु द्रव्येषु सङ्गच्छते, यतः सर्वेषु द्रव्येषु परिमाणगुणः अस्त्येव। संख्यादिषु गुणेषु सामान्ये वा कर्मणि वा अभावे वा परिमाणाख्यगुणो नास्ति। अतः नातिव्याप्तिः न अव्याप्तिः एतल्लक्षणं युक्तं। तत्र शब्दस्यापि मीमांसादर्शने द्रव्यत्वं स्वीक्रियते, तस्यापि विभुत्वात् परममहत्परिमाणत्वम् अस्ति इति मत्वा परममहत्परिमाणाधारत्वेन तस्य द्रव्यत्वं सङ्गच्छते। एवञ्च द्रव्यलक्षणम् अत्र विवेचितं, परिमाणगुणाधारो द्रव्यम् इति द्रव्यलक्षणं। तदनन्तरं द्रव्यसंख्याविचारः प्रवर्तते। परिमाणगुणाधारो द्रव्यमिति द्रव्यलक्षणं ग्रन्थे अत्र स्वीक्रियते इत्युक्तं। केवलं परिमाणेति विशेषणं विहाय गुणाधारो द्रव्यमिति लक्षणमुच्यते चेत् गुणेषु जात्यादिषु च अतिव्याप्तिः स्यात्। अतिव्याप्तिर्नाम लक्षणदोषः। असाधारणधर्मो लक्षणमित्युच्यते, अर्थात् यस्य लक्षणं क्रियते तस्य परिचायको धर्मः लक्षणं भवति। तल्लक्षणं लक्ष्यात् भिन्ने क्वचित् गच्छति चेत् अतिव्याप्तिदोषग्रस्तम् इत्युच्यते। यथा गोः लक्षणे शृङ्गित्वं गोर्लक्षणमित्युच्यते चेत् महिषादौ अतिव्याप्तिः। अव्याप्तिरपि लक्षणस्य दोषत्वेन गृह्यते। यथा श्वेतवर्णयुक्ता गौः इति गोर्लक्षणमुच्यते चेत् कृष्णवर्णयुक्तायां गविलक्षणं न गच्छति इति अव्याप्तिः। असम्भवोऽपि एकः लक्षणदोषः। यथा एकशपत्वं गोर्लक्षणमुच्यते चेत् सर्वासु गोव्यक्तिषु शपद्वयं दृश्यते इति कस्मिन्नपि लक्ष्ये लक्षणं न गच्छति इति अत्र लक्षणे असम्भवदोषः। प्रकृते गुणाधारो द्रव्यमित्येव उच्यते चेत् संख्याख्यगुणस्य गुणादिष्वपि एकं रूपम् एका जातिः इत्यादि प्रतीत्या आधारत्वमस्ति। अतः गुणादिषु अतिव्याप्तिः। तदर्थं परिमाणगुणाधारो द्रव्यमिति लक्षणं स्वीक्रियते। परिमाणगुणश्च द्रव्येष्वेव अस्ति, न तु गुणादिषु। अतः नातिव्याप्तिः। मीमांसादर्शने बाष्टप्रस्थाने कौमारिलप्रस्थाने शब्दस्यापि द्रव्यत्वं स्वीक्रियते। शब्दे च विभुत्वात् परिमाणगुणः अस्त्येवेति नाव्याप्तिः। न च द्रव्यगुणयोः कार्यकारणभावाङ्गीकारात् कार्यकारणयोः समानकालिकत्वं न सम्भवति इति द्रव्योत्पत्तेः द्वितीयक्षणे एव परिमाणगुणस्य आधारो द्रव्यं भवति। प्रथमक्षणे तु द्रव्ये गुणस्य आधारत्वं नास्ति इति तत्र द्रव्ये लक्षणस्य समन्वयो न भवति इति अव्याप्तिरिति वाच्यम्। मीमांसकानां भाट्टानां मते अत्र द्रव्यलक्षणे अव्याप्तिर्नास्ति। प्रथमक्षणे अपि द्रव्ये गुणः अस्त्येव, यतः भाट्टमते द्रव्यगुणयोः तादात्म्यसम्बन्धः स्वीक्रियते। अतः समानकालिकयोरेव द्रव्यगुणयोः तादात्म्यसम्बन्धः। समानकालिकयोरपि द्रव्यगुणयोः कार्यकारणभावः प्रतीतः अपाकर्तुं न शक्यते। मृद्घटः मृदिघटः इति प्रत्यक्षेण प्रबलप्रमाणेनैव गुणगुणयोः उपादानोपदेयभावः दृश्यते। अतः अनुमानादिना तस्य बाधाभावात् प्रथमक्षणेपि द्रव्यं गुणस्य आधारः एव अस्ति इति नास्ति दोषः। न्यायदर्शने द्रव्यगुणयोः समवायसम्बन्धः स्वीक्रियते। स च सम्बन्धः भिन्नानामेव भवति, अभेदं न सहते इति न्यायदर्शने एव अयं नियमः उत्पन्नं द्रव्यं क्षणमगुणं निष्क्रियञ्च तिष्ठति इति। अतः तार्किकाणां मते गुणाश्रयो द्रव्यमिति लक्षणे प्रथमक्षणे द्रव्ये लक्षणस्य अव्याप्तिः। अतः परिष्कारः अपेक्षते। किञ्च गुणाश्रयो द्रव्यमिति तार्किकाणां लक्षणं संख्याख्यगुणाश्रये गुणादौ अतिव्याप्तञ्च। अतः न्यायदर्शने एव लक्षणस्य परिष्कारः अपेक्षितः। भाट्टमते तु परिमाणगुणाधारो द्रव्यं लक्षणमिदं निर्दुष्टम्। अतएव मानवीयोदये उक्तं
परिमाणगुणाधारो द्रव्यं द्रव्यविदो विदुः। द्रव्यभेदाः तार्किकाः पृथिवी जलं तेजः वायुः आकाशः कालः दिग् आत्मा मनः इति नवद्रव्याण्येव सन्ति इति वदन्ति। भाट्टमते तु द्रव्यम् एकादशविधं। तानि पृथिवी जलं तेजः वायुः आकाशः कालः दिग् आत्मा मनः शब्दः तमः इति एकादश। उक्तञ्च ग्रन्थे पृथिवी सलिलं तेजः पौमानस्तमस्तथा व्योमकालदिगात्मानो मनःशब्द इति क्रमात् एकादशविधं चैतत् कुमारिलमते मतं। तार्किकाः शब्दस्य गुणत्वं तमसः तेजसः अभावः अर्थात् तमसः अभावे अन्तर्भावः इति वदन्तः एतद्वयं विहाय नवद्रव्याणि इति प्रतिपादयन्ति। परिमाणगुणाधारत्वात् शब्दस्य तमसश्च द्रव्यत्वमेव युक्तमिति भाट्टमते एतद्द्रव्यद्वयं मिलित्वा एकादशद्रव्याणि भवन्ति। पदार्थस्य सामान्यज्ञानानन्तरमेव विशेषज्ञानार्थं जिज्ञासा भवति इति द्रव्यपदार्थस्य सामान्यतः ज्ञाने जाते इदानीं द्रव्यविशेषाणां चर्चा क्रियते। अत्र ग्रन्थे पृथिवी सलिलं तेजः वायुः तमः आकाशः कालः दिग् आत्मा मनः शब्दः इति क्रमः आश्रितः। तेनैव क्रमेण चर्चा क्रियते। पृथिवी द्रव्यं गन्धवती पृथिवी इति पृथिव्याः लक्षणं। सा पृथिवी वृक्षपर्वतादिरूपा घ्राणेन्द्रियरूपा शरीररूपेति त्रिविधा। आत्मनः भोगायतनं शरीरं भोगश्च सुखदुःखान्यतरसाक्षात्कारः। शरीरं चतुर्विधं जरायुजम् अंडजं स्वेदजम् उद्भिज्जं। जरायुजं शरीरं मनुष्यादीनां, अंडजं शरीरं पक्षिणां, स्वेदजं मशकादि, उद्भिज्जं वृक्षादिशरीरम्। अत्र प्राभाकराः वृक्षादीनां शरीरं नास्त्येवेति उद्भिज्जं शरीरं नाङ्गीकुर्वन्ति। परन्तु भाट्टाः मशाने जायते वृक्षः कंकघृद्रनिषेवितः इति पुराणे वृक्षादिरूपेण जीवः जायते इति श्रवणातो वृक्षादीनाम् उत्पत्तिवर्धनक्षयादिदर्शनाच्च शरीरत्वमेवेति वदन्ति। उद्भिज्जं शरीरं वृक्षादिपृथिवीद्रव्याणां युक्तमेवेति मन्यन्ते। तार्किकाः वाचस्पतिमिश्रप्रभृतयः चेष्टावत्वम् इन्द्रियवत्वं वा शरीरत्वमिति लक्षणम् अनुसरन्तः वृक्षादीनां शरीरं नास्तीति वदन्ति। ग्रन्थकारैः तन्मते किमपि दूषणं न क्रियते। तन्मतरीत्या त्रिविधमेव शरीरं चेत् ग्रन्थकाराणां तत्र विरोधो नास्ति। प्राभाकराः श्मशाने जायते वृक्षः इति पुराणवचनानां कार्यपरत्वाभावात् अप्रामाण्यम् अर्थात् वेदाः यागादिकर्मनिरूपणे एव प्रमाणं। वस्तुवृत्तकथने अर्थात् वृक्षाणां शरीराणि सन्ति आत्मा अस्ति इत्यादि निरूपणे वेदाः न प्रमाणम् इति यद्वदन्ति तद् अवश्यं खण्डनीयं। वस्तुवृत्तकथनेपि वेदानां प्रामाण्यम् अस्त्येवेति भाट्टैः स्वीक्रियते। अतः उक्तपुराणवचनेन वृक्षादीनामपि शरीरम् अस्ति इति ज्ञायते। इति शरीरं चतुर्विधमिति ग्रन्थकाराः स्वीकुर्वन्ति। जलं स्वाभाविकद्रवत्वादिकरणं जलं। जलं सरित् सागरादिरूपं करकादिरूपं च। रसनेन्द्रियमपि जलस्यैव रूपं। तेजः उष्णस्पर्शगुणाश्रयः तेजः। सूर्यचन्द्राग्निनक्षत्रादिरूपं सुवर्णादिरूपं नयनेन्द्रियरूपं च। तेजोद्रव्यस्य रूपस्पर्शौ क्वचिद् उद्भूतौ दृश्येते यथा तप्तलोहितपिण्डादौ, क्वचिद् अनुद्भूतौ दृश्येते यथा नयनेन्द्रिये, क्वचिद् अभिभूतौ रूपस्पर्शौ यथा सुवर्णे दृश्येते। तेजोद्रव्यस्य रूपस्पर्शयोर्मध्ये क्वचित् एकमेकम् अनुद्भूतम् इति द्विविधं तेजः। प्रदीपप्रभामण्डले रूपम् उद्भूतं स्पर्शश्च अनुद्भूतः। उष्णजले रूपम् अनुद्भूतं स्पर्शः उद्भूतः। अभिभवोऽपि त्रिविधः। रूपस्पर्शयोः उभयो अभिभवः क्वचिद् यथा सुवर्णे सुवर्णस्य पार्थिवांशयुक्तत्वाद् पार्थिवांशस्यैव रूपं स्पर्शश्च अनुभूयेते। चन्द्रिकायां जलस्पर्शात् उष्णस्पर्शस्य विभवः झटिति प्रक्षिप्ते जले तप्तजले तेजोद्रव्यस्य रूपाभिभवः दृश्यते। वायुः अरूपत्वे से स्पर्शवान् वायुः स च मन्दवातनिश्वासादिरूपः त्वगिन्द्रियरूपश्च। वायुः त्वगिन्द्रियग्राह्यः प्रत्यक्ष इति भाट्टानां मतं। तार्किकास्तु
वायुः अनुमेय इति वदन्ति। तत्र अनुष्णशीतस्पर्शस्य अनुभूयमानस्य आश्रयतया वायुद्रव्यं कल्प्यते। तथा हि सर्वैः अनुष्णशीतस्पर्शः प्रत्यक्षम् अनुभूयते, सः कस्य गुणः इति विचारे न तावत् आकाशादीनां गुणः इति वक्तुं शक्यते। आकाशादीनाम् अस्पर्शवत्वात् नापि जलतेजसो गुणः इति युक्तं तयोः शीतोष्णस्पर्शवत्वात्। अर्थात् जलस्य शीतस्पर्शः तेजसश्च उष्णस्पर्शः स्वीक्रियते। नापि पृथिव्या गुणः नयनेन्द्रियग्राह्यत्वाभावात्। पृथिव्यां स्पर्शगुणस्य रूपसामानादिकरणदर्शनात् अनुष्णशीतस्पर्शस्य पृथिव्या गुणत्वे अनुष्णशीतस्पर्शानुभवेन सह तदाश्रयस्य पृथिवीद्रव्यस्य प्रत्यक्षं स्यात्। अतः परिशेषात् अनुष्णशीतस्पर्शाश्रयतया वायुः सिद्ध्यति इति तार्किकाणाम् आशयः। भाट्टास्तु शीतादिषु स्पर्शविशेषेषु अनुभूयमानेषु शीतो वायुः, उष्णो वायुः, औष्णशीतो वायुः इति वायुद्रव्यस्य एकस्य प्रत्यभिज्ञायमानत्वात् कृष्णो घटः, पीतो घटः, रक्तो घटः इति अनेकरूपवस्तु एकघटद्रव्यस्य प्रत्यक्षवत् अनेकस्पर्शवद् वायुद्रव्यं प्रत्यक्षमित्येव स्वीकारे लाघवं प्रयोगोऽपि भवति। वायुः प्रत्यक्षः महत्त्ववत्वे अनन्द्यत्वे च सति स्पर्शवत्वात् घटवत्। वायुः प्रत्यक्षः भूतत्वात् घटवत्। आकाशस्यापि प्रत्यक्षत्वं भाट्टमते स्वीक्रियते इति आकाशे नास्ति व्यभिचारः। प्रत्यक्षेणैव वायुः सिद्ध्यतीति तदर्थम् अनुमानेन पारिशेष्याद् वायुः सिद्ध्यतीति तार्किकाणां पक्षे गौरवम्। अतः सः पक्षात् निराकृतः। उक्तञ्च कल्पनालाघवं यत्र तं पक्षं रोचयामहे, कल्पनागौरवं यत्र तं पक्षं न सहामहे। तमः अस्पर्शत्वे सति रूपवत्तमः। तमसः रूपं कृष्णरूपं। तमसः ग्राहकम् इन्द्रियं चक्षुः। पृथिव्यादिद्रव्याणां चाक्षुषे प्रत्यक्षे आलोकः सहकारिकारणम्। आलोक एव घटादीनाम् अवलोकनं भवितुमर्हति, न तु आलोकाभावे। अतः पृथिव्यादीनां चाक्षुषप्रत्यक्षे आलोकः कारणम् आलोकप्रकाश्या घटादयः। तमसस्तु प्रकाशः आलोकेन न भवति, आलोकतमसोः परस्परं विरोधात्। अतः तमः आलोकाभावप्रकाश्यं। भाट्टप्रस्थानमनुसरन्तः केचिन् मानरत्नावलीकारादयः नीलोत्पलस्य नीलगुणवत् तमः पृथिवीगुणः इति वदन्तः तमसः अन्तर्भावं गुणेषु वदन्ति। एतन्मतानुसारेण दशद्रव्याणि 25 गुणाश्च भवन्ति। उभयतापि अर्थात् तमः द्रव्यं भवतु गुणो वा भवतु भावपदार्थः इत्येव भाट्टानां मतं। तार्किकास्तु आलोकाभाव एव तमः इति तमसः अभावत्वमेव युक्तं। तथा हि पृथिवीजलतेजोद्रव्येषु रूपस्य स्पर्शेन सामानादिखण्यदर्शनात् तमसि स्पर्शाभावात् रूपमपि नास्ति इति ज्ञाते कृष्णरूपवत्वेन तमसः ज्ञानं भ्रमात्मकमेव। तमः चलतीति प्रतीतिरपि आलोकस्य आनयन अपसारणनिबन्धनेति तमसि रूपं कर्म वा उभयोपि नास्ति इति तमसा द्रव्यत्वं न युज्यते। आलोकाभावादेव कृष्णं तमः इति प्रतीतिः, अतः तमसः पृथिवीरूपत्वमपि न युक्तं। तदेवं तमः आलोकाभावात्मकमेवेति तार्किकाणां मतं। भाट्टास्तु तमः कृष्णं व्यक्तमस्थित इति श्रुत्यैव तमसः भावपदार्थत्वं ज्ञायते। तमसि स्पर्शाभावात् रूपवत्वज्ञानं भ्रमात्मकमिति तार्किकाणां कथमपि न युक्तं। तथा सति वायोरपि रूपाभावात् स्पर्शवत्वज्ञानं भ्रमात्मकं स्यात्। तदेवं तमसि नीलं तमः चलतीति प्रतीतेः भ्रमत्वाभावात् तमसः भावपदार्थत्वमेवेति भाट्टैः स्वीक्रियते। उक्तञ्च गुणकर्मादिसद्भावादस्तीति प्रतिभासतः प्रतियोग्यस्मृतेश्चैव भावरूपं ध्रुवन्तमः। तमो विषये प्राभाकरमतं। तमः इति तत्त्वमेव नास्ति। आलोक अदर्शने आत्मग्रहणे नीलद्रव्यस्य स्मरणे ग्रहणस्मरणयोः भेदाग्रहनिबन्धनः तमो नैल्यव्यवहारः। वस्तुतः तमः नास्त्येव इति भाट्टानां मतं नास्ति प्राभाकराणां मतं। भाट्टानाम् अस्य समाधिः आत्मग्रहणनीलद्रव्यस्मरणयोः भेदाग्रहनिबन्धनः तमो नैल्यव्यवहारश्चेत् अहं नीलः इति प्रतीतिः स्यात्, न तु इदं नीलमिति।
तस्मात् नीलं तमः इति अबाधितप्रतीत्या तमसः भावपदार्थत्वमेव युज्यते। एतावता पृथिवी जलं तेजः वायुः तमः इति पञ्चद्रव्याणि भाट्टमतरीत्या विचारितानि। एतानि पञ्चद्रव्याणि अवयविद्रव्याणि। अवयविद्रव्याणि इत्युक्तौ अवयवद्रव्यैः आरब्धानि। अस्मिन् प्रसङ्गे अत्र ग्रन्थे तार्किकाणां परमाणुकारणवादः उपपाद्य निराकृतः। तार्किकाणां परमाणुकारणवादः सर्गाद्यकाले परमेश्वरः परमाणुभिः जणकादिक्रमेण निखिलम् अवयविद्रव्यं कुलालः घटमिव विरचयति। वेदराशिमपि कविः काव्यमिव रचयति। अन्ते पुनः संवारकाले महाप्रलये अवयविद्रव्यं परमाणुपर्यन्तं विनाशयति। अत्र सृष्टौ ईश्वरः निमित्तकारणं परमाणवः समवायिकारणभूताः। संयोगश्चादौ परमाणुद्वयसंयोगः असमवायिकारणं। जीवानाम् अदृष्टमपि निमित्तकारणमिति तार्किकाणां सृष्टिप्रक्रिया। अयमेव परमाणुकारणवादः। तार्किकाणां परमाणुवादस्य समीक्षणं। भाट्टैः परमाणवः अर्थात् तार्किकसम्मताः परमाणवः अनुमानैकगम्याः योगिनां प्रत्यक्षगम्या वा नाङ्गीक्रियन्ते। भाट्टाः लोकसिद्धाः वातायने रविकिरणेषु दृश्यमानाः सूक्ष्मद्रव्यविशेषाः परमाणवः। तद् अतिरिक्तानां स्वीकारस्य तेषां कारणपरम्परायाः चिन्तायाश्च अपेक्षा नास्ति इति मन्यन्ते। उक्तं जालरन्ध्रविसरद्रवितेजो जालभासुरपदार्थविशेषान् अल्पकानिह पुनः परमाणून् कल्पयन्ति हि कुमारिलशिष्याः। अतीन्द्रियविषयस्य साक्षात्कारे समर्थाः योगिनोपि भाट्टैः न स्वीक्रियन्ते। प्रपञ्चस्य आत्यन्तिकविनाशोऽपि न स्वीक्रियते। न कदापि अनीदृशं जगत् इति भाट्टानां मतं। वेदाश्च नित्याः ईश्वरेण निर्मिताः न सन्ति। ज्ञानानां प्रामाण्यं स्वतः अर्थात् ज्ञानग्राहककारणेनैव ज्ञानानां प्रामाण्यम् उत्पद्यते ज्ञायते च। अतः वेदानां स्वतः प्रामाण्यमिति भाट्टानां राद्धान्तः। प्रमाणानां प्रामाण्यविचारः। प्रमाणानां प्रामाण्यं स्वतः परतो वा इति विषये दार्शनिकानां मतभेदाः सन्ति बहवः। ग्रन्थे अत्र सन्दर्भे प्रमाणानां प्रामाण्यविषये विचारः कृतः। वेदानां स्वतः प्रामाण्यम् इति प्रतिपादनार्थम् अयं विचारः प्रसक्तः। तथा हि प्रमाणानां प्रामाण्यम् अप्रामाण्यञ्च स्वत इति सांख्या मन्यन्ते। प्रामाण्यम् अप्रामाण्यञ्च परत इति तार्किकाः मन्यन्ते। अप्रामाण्यं स्वतः प्रामाण्यं परत इति बौद्धाः मन्यन्ते। मीमांसकास्तु प्रत्यक्षादिप्रमाणैः घटादिपदार्थेषु ज्ञातेषु निष्कम्पप्रवृत्तेर्दर्शनात् प्रामाण्यं स्वतः अप्रामाण्यं परतः इति स्वीकुर्वन्ति। उक्तञ्च अथ प्रामाण्यविषये वादिनो बहुधा जगुः वदन्ति केचित् प्रामाण्यम् अप्रामाण्यमिति स्वतः उभयं परतः प्राहुरक्षपात् पक्षिलादयः। अप्रामाण्यं स्वतस्तत्र प्रामाण्यं परतो विदुः। बौद्धा मीमांसकास्तत्र प्रामाण्यं तु स्वतो विदुः। अप्रामाण्यं तु परतस्तत्र चिन्ता विधीयते। अत्र सांख्यमते प्रामाण्याप्रामाण्ययोः स्वतस्त्वे क्वापि सन्देहो न स्यात्। तार्किकाणां पक्षे प्रामाण्यस्य परतस्त्वे सर्वदा सन्देहः स्यात्। बौद्धानां मते अप्रामाण्यस्य स्वतस्त्वे घटादिज्ञानानन्तरं निष्कम्पप्रवृत्तिर्न स्यात्। अतः मतत्रयमपि न युक्तमिति ज्ञायते। प्रामाण्यं स्वतः अप्रामाण्यं परतः इत्येव स्वीकार्यम् इति मीमांसकानां मतं। वेदानां पुरुषप्रणीतत्वाभावात् पुरुषमात्रनिष्ठानां भ्रमप्रमादकरणापाटवविप्रलिप्सात्मकानां चतुर्णां दोषाणां वेदे प्रसक्तेरभावात् प्रमाणानां स्वतस्त्वात् वेदाः स्वतः प्रमाणभूता इति युक्तम्। आकाशं प्रत्यक्षगम्यं नित्यं विबुद्धव्यं निरवयवं घटाद्युपादिवशात् घटाकाशादिव्यपदेशं लभते। कर्णशुष्कुल्युपादिवशेन श्रोत्रेन्द्रियव्यपदेशं च लभते। तार्किकाः पुनः आकाशस्य प्रत्यक्षत्वं नेष्यन्ति। अनुमानेन आकाशं साधयन्ते। तत्र भाट्टानां समाधिः। भाट्टास्तु शब्दगुणाश्रयत्वेन द्रव्यान्तरं न सिद्ध्यति। सिद्धद्रव्यस्यैव शब्दः गुणः इति कल्पनायां लाघवात्। शब्दः गुणोऽपि नास्त्येव
अतः अनुमानेन आकाशो नैव सिद्ध्यति। तस्मात् आकाशस्य प्रत्यक्षत्वाभावे तस्य स्वरूपमेव न सिद्ध्येत। इह आकाशे पक्षिणः इति प्रत्यक्षेणैव आकाशो ज्ञायते इति भाट्टानां मतं। कालः प्रत्यक्षगम्यः नित्यः विभुः निरवयोद्रव्यम् उपाधिवशात् 15 निमेषाः काष्ठाः ताभिस्त्रिंशता मुहूर्तः इत्यौपाधिकभेदव्यवहारो भवति। दिक् पूर्वापरादिप्रत्ययानां हेतुः प्रत्यक्षगम्या विभुद्रव्यम्। अत्र ग्रन्थे भाट्टमतेन दिक्काल आकाशानां प्रत्यक्षत्वं स्वीक्रियते इति तार्किकमतात् विशेषः। अत्र प्रयोगः दिक्कालाकाशाः प्रत्यक्षाः अमनस्त्वे सति विभुत्वाद् आत्मवदिति। तदेवं भाट्टमते दिक्कालाकाशानां नित्यत्वम् अनवयवद्रव्यत्वं विभुत्वं प्रत्यक्षगम्यत्वं च प्रतिपादितानि। आत्मा चैतन्याश्रयः मानसप्रत्यक्षगम्यः देहेन्द्रियज्ञानसुखेभ्यो भिन्नः विभुः नित्यः नानाभूतः भोगस्वर्गापवर्गभाक् भवति। उक्तञ्च स च देहेन्द्रियज्ञानसुखेभ्यो व्यतिरिच्यते नानाभूतो विभुर्नित्यो भोगस्वर्गापवर्गभाक्। अत्र आत्मनः देहेन्द्रियज्ञानसुखेभ्यो भिन्नत्वकथनेन देहेन्द्रियात्मवादिनः चार्वाकाः ज्ञानात्मवादिनः योगाचाराः आत्मनः आनन्दरूपत्वम् अङ्गीकुर्वन्तः एकत्वम् अङ्गीकुर्वन्तः शाङ्करवेदान्तिनः नानाभूत इति कथनेन निरस्ताः। विभुर्नित्य इति कथनेन क्षणिकत्ववादिनः बौद्धाः शून्यवादिनः माध्यमिकाश्च निरस्ताः। मनः सुखाद्युपलब्धिसाधनम् इन्द्रियम् आन्तरं मनः मनसः विभुपरिमाणत्वम् अक्रियावत्वञ्च भाट्टैः स्वीक्रियेते। विभुत्वं नाम सर्वमूर्तद्रव्यसंयोगित्वं। यद्यपि मनः विभुपरिमाणकं तथापि शरीरोपाधिनैव बहिरिन्द्रियानुसारेणैव कार्यं करोति। बहिरिन्द्रियपरतन्त्रं मनः बाह्यार्थग्रहणे इति स्वीक्रियते। शब्दः श्रोत्रमात्रेन्द्रियग्राह्यः शब्दत्वजातिमान् शब्दः सर्वगतो नित्यद्रव्यविशेषः शब्दः इति भाट्टमते स्वीक्रियते। शब्दस्य आकाशविशेषगुणत्वं तार्किकाः वदन्ति। भाट्टास्तु शब्दस्य निराश्रयतयैव प्रतीतेः द्रव्यत्वमेव युक्तमिति मन्यन्ते। सोऽयङ्गका इति प्रत्यभिज्ञया शब्दस्य नित्यत्वं ज्ञायते। अतः शब्दः नित्यद्रव्यरूपत्वं शब्दस्य स्वीकुर्वन्ति भाट्टाः। विषयसङ्ग्रहः इदानीम् उच्यते। एतावता भाट्टमते किन्नाम द्रव्यं कति द्रव्याणि स्वीकृतानि इति अत्र विचारितानि। परिमाणगुणाधारो द्रव्यमिति द्रव्यस्य लक्षणं भाट्टमतस्य न्यायमताद् विशिष्टं तत् प्रतिपादितं। तदनन्तरं द्रव्यसंख्याविषयेपि भाट्टमते 11 द्रव्याणि स्वीक्रियन्ते। तार्किकाः 9 द्रव्याणि वदन्ति। तत् 9 द्रव्याणां मध्ये तमसः शब्दस्य च द्रव्यत्वं तार्किकाः नेष्यन्ति। अतः तार्किकमते 9 द्रव्याणि भाट्टमते तु 11 द्रव्याणि। अत्रैव मध्ये परमाणुकारणवादोऽपि निराकृतः। यथा नैयायिकैः यः परमाणुः स्वीकृतः सः परमाणुः भाट्टैः नाङ्गीक्रियते। त्रसरेणुरेव परमाणु इति भाट्टानां मतं। तदुपरि चिन्तायाः अपेक्षा नास्ति। परमाणवः योगिनां प्रत्यक्षगम्या इति न्यायमतं तत्तु भाट्टैः न स्वीक्रियते। यतः भाट्टमते योगिने एव न स्वीकृताः। कुत इति चेत् अयं योगी सर्वज्ञः इति ज्ञानं कथं भवति? असर्वज्ञेन अयं सर्वज्ञ इति ज्ञानं भवितुं नार्हति। अतः सर्वज्ञेनैव अयं सर्वज्ञ इति ज्ञातुं शक्यते। अतः सर्वज्ञ इति निर्णयाभावात् योगी नास्त्येव इति परमाणुकारणवादः निराकृतः। तदनन्तरं स्वतःप्रामाण्यवादोऽपि अत्र प्रतिपादितः। एवञ्च वेदस्य स्वतःप्रामाण्यम् अत्रैव सन्दर्भे प्रतिपादितं। द्रव्याणि च
आकाशकालदिगात्मनां प्रत्यक्षत्वम् अंगीक्रियते भाट्टमते इति विशेषः। भाट्टमते आकाशस्य प्रत्यक्षत्वं कालस्यापि दिग्द्रव्यस्यापि आत्मनोपि। आत्मा मनसा प्रत्यक्षेण गृह्यते इति भाट्टैः स्वीक्रियते। अस्मिन् विषये महती चर्चा कृता। तदनन्तरं शब्दस्यापि द्रव्यत्वमेव युक्तमिति शब्दस्य द्रव्यत्वं भाट्टैः स्वीक्रियते। यतः सोऽयङ्गकारः इति प्रतीयते, शब्दस्य निराश्रयत्वेनैव शब्दः प्रतीयते। अतः शब्दस्य गुणत्वं नास्ति, नित्यत्वमपि प्रत्यभिज्ञा सिद्ध्यति। अतः शब्दः नित्यः इत्यपि स्वीक्रियते, द्रव्यात्मकत्वमपि शब्दस्य स्वीक्रियते। तदेवम् आहत्य भाट्टमते 11 द्रव्याणि सन्ति इति अस्मिन् पाठे अस्माभिः विचारः कृतः। अग्रे गुणविवेचनम् इति पाठः भविष्यति। तदर्थं सर्वेषां भवतां कृते धन्यवादः। नमो नमः।